नमस्कारः। नवमीकक्ष्यायाः मणिका इति अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं नवदशस्य अभ्यासस्य द्वितीयं भागं पठामः। अस्मिन् अभ्यासे वयं शत्रुप्रत्ययस्य द्वितीयं भागं पठामः। अधुना वयं शत्रुप्रत्ययान्तानां द्विवचनं वाक्येषु पश्यामः। एतस्मिन् चित्रे शिष्यौ किं कुरुतः? शिष्यौ हसतः। शिष्यौ चित्रं पश्यतः। हसन्तौ शिष्यौ किं पश्यतः? हसन्तौ शिष्यौ चित्रं पश्यतः। अत्र शिष्यौ हसतः एवं पश्यतः च। हसन् इति शत्रुप्रत्ययान्तं शिष्यौ इत्यस्य विशेषणम्। अत्र शिष्यौ इति पुल्लिङ्गे प्रथमाविभक्तौ द्विवचने वर्तते। अतः हसत् इति शत्रुप्रत्ययान्तमपि पुल्लिङ्गे प्रथमाविभक्तौ द्विवचने हसन्तौ इति भवति। छात्रे किं कुरुतः? छात्रे पठतः। पठन्त्यौ छात्रे किं न कुरुतः? पठन्त्यौ छात्रे न हसतः। अत्र छात्रे इति विशेष्यम् अस्ति। तत् कर्तृपदं वर्तते। तत् स्त्रीलिङ्गे प्रथमाविभक्तौ द्विवचने वर्तते। पठत् इति शत्रुप्रत्ययान्तं तस्य विशेषणम्। अतः तदपि स्त्रीलिङ्गे प्रथमाविभक्तौ द्विवचने भवति। अतः पठन्त्यौ इति भवति। पत्रे पततः। पत्रे वायुना नीयेते। अत्र पत्रे इति कर्तृपदं नपुंसकलिङ्गे प्रथमाविभक्तौ द्विवचने वर्तते। के वायुना नीयेते? पतति पत्रे वायुना नीयेते। अत्र पतत् इति शत्रुप्रत्ययान्तं पत्रे इत्यस्य विशेषणम्। अतः तदपि नपुंसकलिङ्गे प्रथमाविभक्तौ द्विवचने वर्तते। अश्वौ धावतः। अश्वौ न स्खलतः। प्रथमवाक्यम् अश्वौ धावतः इति। द्वितीयं वाक्यम् अश्वौ न स्खलतः। धावत् इति शत्रुप्रत्ययान्तं पदम्। एतत् अश्वौ इत्यस्य विशेषणम्। अतः अश्वौ इति शब्दवत् धावत् इति शत्रुप्रत्ययान्तमपि पुल्लिङ्गे प्रथमाविभक्तौ द्विवचने भवति। वाक्यमेवं भवति। धावन्तौ अश्वौ न स्खलतः। बालिके गच्छतः। बालिके वार्तालापं कुरुतः। अस्य वाक्यम् एवं भवति। गच्छन्त्यौ बालिके वार्तालापं कुरुतः। मित्रे क्रीडतः। मित्रे जलपानम् अपि न कुरुतः। अस्य वाक्यम् एवं भवति। क्रीडति मित्रे जलपानम् अपि न कुरुतः। अधुना शत्रुप्रत्ययान्तानां त्रिषु लिङ्गेषु बहुवचनं पश्यामः। उदाहरणार्थं चित्रं पश्यन्तु। मयूराः किं कुर्वन्ति? मयूराः नृत्यन्ति। कीदृशाः मयूराः शोभन्ते? नृत्यन्तः मयूराः शोभन्ते। अस्मिन् वाक्ये मयूराः इति पुल्लिङ्गे प्रथमाविभक्तौ बहुवचने वर्तते। तस्य विशेषणं वर्तते नृत्यत् इति शत्रुप्रत्ययान्तं पदम्। अतः एतदपि पुल्लिङ्गे
प्रथमाविभक्तौ बहुवचने नृत्यन्तः इति भवति। अस्मिन् चित्रे महिलाः किं कुर्वन्ति? महिलाः पचन्ति। पचन्त्यः महिलाः किं कुर्वन्ति? पचन्त्यः महिलाः वार्तालापं कुर्वन्ति। महिलाः पचन्ति, वार्तालापम् अपि कुर्वन्ति। अत्र महिलाः इति कर्तृपदं वर्तते। एतत् पदं स्त्रीलिङ्गे प्रथमाविभक्तौ बहुवचने वर्तते। पचत् इति अस्य विशेषणम्। अतः एतदपि पदं स्त्रीलिङ्गे प्रथमाविभक्तौ बहुवचने भवति। तदा पचन्त्यः इति भवति। दाडिमानि पतन्ति। दाडिमानि इति कर्तृपदं नपुंसकलिङ्गे प्रथमाविभक्तौ बहुवचने वर्तते। पतत् इति शत्रन्तं पदम् अस्य विशेषणम्। अतः एतदपि नपुंसकलिङ्गे प्रथमाविभक्तौ बहुवचने पतन्ति इति भवति। पतन्ति दाडिमानि शीर्यन्ते। वानराः कूर्दन्ति, वानराः न पतन्ति। अत्र वाक्यद्वयं वर्तते खलु? तस्मिन् कर्तृपदं किम्? वानराः इति। वानराः इति पुल्लिङ्गे प्रथमाविभक्तौ बहुवचने वर्तते। कूर्दत् इति शत्रुप्रत्ययान्तं पदम् वानराः इत्यस्य विशेषणम्। अतः एतदपि पुल्लिङ्गे प्रथमाविभक्तौ बहुवचने भवति। कूर्दन्तः वानराः न पतन्ति। नार्यः जलम् आनयन्ति, परं नार्यः वार्तालापं कुर्वन्ति। अत्र पश्यन्तु, नार्यः जलम् आनयन्ति, वार्तालापम् अपि कुर्वन्ति। नार्यः इति कर्तृपदं स्त्रीलिङ्गे प्रथमाविभक्तौ बहुवचने वर्तते। आनयन्त्यः इति शत्रुप्रत्ययान्तं पदमपि स्त्रीलिङ्गे प्रथमाविभक्तौ बहुवचने भवति। जलम् आनयन्त्यः नार्यः वार्तालापं कुर्वन्ति। पुष्पाणि विकसन्ति, पुष्पाणि कस्मै न रोचन्ते। अत्र पुष्पाणि इति कर्तृपदं वर्तते। विकसत् इति शत्रुप्रत्ययान्तं पदं तस्य विशेषणं भवति। पुष्पाणि इति नपुंसकलिङ्गे प्रथमाविभक्तौ बहुवचने वर्तते। अतः विकसत् इति विशेषणमपि नपुंसकलिङ्गे प्रथमाविभक्तौ बहुवचने विकसन्ति इति भवति। विकसन्ति पुष्पाणि कस्मै न रोचन्ते। अत्र एकस्मिन् भागे विशेषणपदानि सन्ति, अपरस्मिन् भागे विशेष्यपदानि सन्ति। तेषां लिङ्गविभक्तिवचनानाम् आधारेण समुचितं सम्मेलनं कुर्मः। प्रथमं विशेषणपदानि पश्यन्तु। प्रसीदन्तः, पूजयतः, भक्षयन्ति, उपसर्पन्, आदिशते, प्रणमन्तीः इति। अधुना विशेष्यपदानि पश्यामः। भूपतये, कन्याः, शिशुः, भक्तान्, सज्जनाः, मातामही इति। प्रसीदन्तः अनेन सह कः शब्दः सम्मिलति? प्रसीदत् इति शत्रन्तम् एतत् पुल्लिङ्गे प्रथमाविभक्तौ बहुवचने वर्तते। सज्जनाः इति पदमपि पुल्लिङ्गे प्रथमाविभक्तौ बहुवचने वर्तते। अतः प्रसीदन्तः सज्जनाः इति वाक्यं भवति। द्वितीयं विशेषणं वर्तते
पूजयतः इति। पूजयत् इति शत्रन्तस्य शब्दस्य पुल्लिङ्गे द्वितीयाविभक्तौ बहुवचने विद्यमानं पदम्। भक्तान् इति पदमपि पुल्लिङ्गे द्वितीयाविभक्तौ बहुवचने वर्तते। अतः पूजयतः भक्तान् इति भवति। भक्षयन्ती इति तृतीयम्। भक्षयन्ती इति पदं भक्षयन्ती इति स्त्रीलिङ्गस्य प्रथमाविभक्तौ एकवचने अस्ति। अत्र विद्यमानेषु पदेषु मातामही इति पदं स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने वर्तते। अतः भक्षयन्ती मातामही इति भवति। उपसर्पन् इति चतुर्थः। अधुना भवन्तः वदन्तु, उपसर्पन् इति पदस्य लिङ्गवचनविभक्तयः के? पुल्लिङ्गं, प्रथमाविभक्तिः, एकवचनञ्च। विशेष्यशब्देषु पुल्लिङ्गे प्रथमाविभक्तौ एकवचने विद्यमानं पदं किम्? शिशुः इति। अतः उपसर्पन् शिशुः इति वाक्यं भविष्यति। आदिशते इति पञ्चमम्। अत्र किंलिङ्गं, का विभक्तिः, किं वचनम्? आदिशत् इति शत्रन्तं, पुल्लिङ्गं, चतुर्थी विभक्तिः, एकवचनम्। विशेष्यपदेषु पुल्लिङ्गे चतुर्थी विभक्तौ एकवचने विद्यमानं पदं किम्? भूपतये इति। अतः आदिशते भूपतये इति वाक्यं भवति। समीचीनम्। अवशिष्टं वर्तते प्रणमन्तीः इति पदम्। एतत् पदं स्त्रीलिङ्गे द्वितीयाविभक्तौ बहुवचने वर्तते। कन्याः इति पदमपि स्त्रीलिङ्गे द्वितीयाविभक्तौ बहुवचने वर्तते। अतः प्रणमन्तीः कन्याः इति भवति। पश्यन्तु, अत्र चीटिकाः सन्ति। तासु चीटिकासु स्त्रीलिङ्गरूपाणि सन्ति। अत्रैव वाक्येषु पुल्लिङ्गरूपाणि अपि सन्ति। उपरि विद्यमानचीटिकानाम् आधारेण अधुना वयं पुल्लिङ्गरूपाणां पुरतः स्त्रीलिङ्गरूपाणि लिखामः। जिघ्रन्ती युवतिः। जिघ्रत् इति शत्रुप्रत्ययान्तम्। जिघ्रन्ती इति स्त्रीलिङ्गे शत्रुप्रत्ययान्तं रूपम्। युवतिः इति स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने विद्यमानं रूपम् अस्ति। अतः स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने जिघ्रन्ती इति। गणयन्ती धनिका। गणयत् इति शत्रुप्रत्ययान्तं पदम् अस्ति। गणयन्ती इति स्त्रीलिङ्गे शत्रुप्रत्ययान्तं रूपम्। धनिका इति स्त्रीलिङ्गं पदं प्रथमाविभक्तौ एकवचने वर्तते। अतः शत्रुप्रत्ययान्तम् अपि स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने भविष्यति। नृत्यन्ती बालिका। नृत्यत् इति शत्रुप्रत्ययान्तम्। नृत्यन्ती इति स्त्रीलिङ्गे शत्रुप्रत्ययान्तं रूपम्। बालिका इति पदं स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने अस्ति। अतः स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने नृत्यन्ती इति भवति। शृण्वन्ती श्रोत्री। शृण्वत् इति शत्रुप्रत्ययान्तम्। शृण्वन्ती इति स्त्रीलिङ्गे शत्रुप्रत्ययान्तं पदम्। श्रोत्री इति स्त्रीलिङ्गं पदम्। एतत्तु स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने अस्ति। अतः स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने शृण्वन्ती इति भविष्यति।
आरोहन्ति वृद्धा। आरोहत् इति शत्रुप्रत्ययान्तम् अस्ति। आरोहन्ति इति शत्रुप्रत्ययान्तं पदम्। वृद्धा इति स्त्रीलिङ्गं पदं प्रथमाविभक्तौ एकवचने अस्ति। अतः शत्रुप्रत्ययान्तम् अपि स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने आरोहन्ति इति भविष्यति। प्रविशन्त्यः छात्राः। प्रविशत् इति शत्रुप्रत्ययान्तम्। प्रविशन्त्यः इति शत्रुप्रत्ययान्तं पदम्। छात्राः इति पदं स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने अस्ति। अतः शत्रुप्रत्ययान्तं पदमपि स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने प्रविशन्ति इति भविष्यति। उदाहरणार्थं नृत्यन् बालकः आभूषणानि धारयति। अत्र नृत्यन् बालकः इति पुल्लिङ्गे वर्तते। अस्य स्त्रीलिङ्गरूपम् उपर्युक्तवाक्येषु वर्तते। पश्यामः। नृत्यन् इत्यस्य स्त्रीलिङ्गरूपं भवति नृत्यन्ति इति। बालकः इत्यस्य बालिका इति भवति स्त्रीलिङ्गरूपम्। उपरि उक्तवाक्येषु नृत्यन्ती बालिका इति वर्तते खलु? तदेव अस्य स्त्रीलिङ्गरूपं भवति। नृत्यन्ती बालिका आभूषणानि धारयति। विद्यालयं प्रविशन्तः छात्राः गुरुं नमन्ति। प्रविशन्तः छात्राः इति पुल्लिङ्गे वर्तते। अस्य स्त्रीलिङ्गरूपं भवति प्रविशन्तः इत्यस्य प्रविशन्त्यः इति भवति। छात्राः इत्यस्य स्त्रीलिङ्गे छात्राः इत्येव भवति। विद्यालयं प्रविशन्त्यः छात्राः गुरुं नमन्ति। पुष्पं जिघ्रन् युवकः हृष्यति। जिघ्रन् युवकः इति पुल्लिङ्गे वर्तते। जिघ्रन् इति शब्दस्य जिघ्रन्ति इति स्त्रीलिङ्गं रूपम्। युवकः इति शब्दस्य स्त्रीलिङ्गे युवती इति भवति। उपर्युक्तवाक्येषु अत्र किं भवति? उपर्युक्तवाक्येषु विद्यमानं जिघ्रन्ती युवती इति स्त्रीलिङ्गरूपम् अत्र भवति। अधुना वाक्यम् पुष्पं जिघ्रन्ती युवती हृष्यति इति। अश्वम् आरोहन् वृद्धः अपतत्। अस्मिन् वाक्ये पुल्लिङ्गं पदं किम्? आरोहन् वृद्धः इति। अत्र आरोहन् शब्दस्य स्त्रीलिङ्गे रूपं किं भवति? आरोहन्ति इति भवति। वृद्धः इति शब्दस्य स्त्रीलिङ्गं रूपं किं भवति? वृद्धा इति भवति। उपर्युक्तवाक्येषु स्त्रीलिङ्गरूपं किमत्र आगन्तुं शक्नोति? आरोहन्ती वृद्धा इति। अश्वम् आरोहन्ती वृद्धा अपतत्। रूप्यकाणि गणयन् धनिकः प्रसीदयति। अत्र वदन्तु पुल्लिङ्गं रूपं किमस्ति? गणयन् धनिकः इति। गणयन्ती धनिका इति अस्य स्त्रीलिङ्गरूपं भवति। रूप्यकाणि गणयन्ती धनिका प्रसीदयति। कथां शृण्वन् श्रोता तूष्णीम् उपविशति। शृण्वन् श्रोता इति पुल्लिङ्गं पदम्। अस्य स्त्रीलिङ्गपदं भवति शृण्वन्ती श्रोत्री इति। कथां शृण्वन्ती श्रोत्री तूष्णीम् उपविशति। अत्र कोष्टके पदद्वयं वर्तते। तस्मिन् एकमेव पदं रिक्तस्थाने युक्तं भवति। तत्पदं विचिन्त्य रिक्तस्थानानि पूरयामः। उदाहरणार्थं जनाः
नद्याः जलं पिबन्ति इति वर्तते। नद्याः इति विशेष्यम्। अत्र कोष्टके प्रवहन्त्याः प्रवहत्यः इति पदद्वयं वर्तते। प्रवहत् इति शत्रन्तं पदम्। प्रवहन्ति इति शत्रन्तस्य स्त्रीलिङ्गरूपम्। एतत् नद्याः विशेषणम्। नद्याः इति स्त्रीलिङ्गे षष्ठीविभक्तौ एकवचने वर्तते। प्रवहन्त्याः इति पदमपि स्त्रीलिङ्गे षष्ठीविभक्तौ एकवचने वर्तते। प्रवहत्यः इति पदन्तु अशुद्धं वर्तते। अतः अस्मिन् प्रवहन्त्याः इति पदमेव भवति। जनाः प्रवहन्त्याः नद्याः जलं पिबन्ति इति। भक्त्या देव्याः वरं प्राप्स्यामि। अत्र कोष्टके वर्तते प्रसीदन्त्याः प्रसीदन्ति इति च। प्रसीदन्ति इति शत्रुप्रत्ययान्तं स्त्रीलिङ्गे विद्यमानं पदम्। देव्याः इत्यस्य विशेषणं वर्तते प्रसीदन्त्याः इति पदम्। देव्याः इति ईकारान्तस्त्रीलिङ्गस्य देवीशब्दस्य पञ्चमीविभक्ति एकवचनं रूपं वर्तते। प्रसीदन्त्याः इति ईकारान्तस्त्रीलिङ्गस्य प्रसीदन्ती शब्दस्य पञ्चमीविभक्तौ एकवचने रूपम्। प्रसीदन्ती इति ईकारान्तस्त्रीलिङ्गस्य प्रसीदन्ती शब्दस्य प्रथमाविभक्ति एकवचनं रूपम्। विशेषणं विशेष्यं च एकस्यामेव विभक्तौ भवतः इति खलु नियमः। अत्र विशेष्यं वर्तते देव्याः इति शब्दम्। अतः प्रसीदन्त्याः इत्येव भवति। भक्त्या प्रसीदन्त्याः देव्याः वरं प्राप्स्यामि इति भवति। भगवन् आपत्तिभ्यः पाहि माम्। अत्र आगच्छद्भ्यः आगच्छन्तीभ्यः इति पदद्वयं वर्तते कोष्टके। आगच्छद्भ्यः इति पदे आगच्छत् इति शत्रुप्रत्ययान्तं प्रातिपदिकम्। तस्य पुल्लिङ्गे अथवा नपुंसकलिङ्गे चतुर्थी एवं पञ्चमी विभक्तौ च बहुवचने आगच्छद्भ्यः इति भवति। आगच्छन्तीभ्यः इति तु आगच्छन्ती इति शत्रुप्रत्ययान्तस्यैव स्त्रीलिङ्गे पञ्चमी विभक्तौ चतुर्थी विभक्तौ च बहुवचनं रूपम्। अत्र आपत्तिभ्यः इति विशेष्यं पदं वर्तते। आपत्ति इति इकारान्तं स्त्रीलिङ्गं वर्तते। तस्य पञ्चमी विभक्तौ बहुवचने आपत्तिभ्यः इति रूपं भवति। अत्र रिक्तस्थाने यत् पदं भवति तदपि स्त्रीलिङ्गे पञ्चमी विभक्तौ बहुवचने विद्यमानमेव पदं भवति। तत् पदं वर्तते आगच्छन्तीभ्यः इति। भगवन् आगच्छन्तीभ्यः आपत्तिभ्यः पाहि माम्। छात्रायाः हस्तात् कलमम् अपतत्। अत्र कोष्टके वर्तते लिखन्त्याः लिखतः इति। लिखन्त्याः इति लिखन्ती इति शत्रुप्रत्ययान्तस्य स्त्रीलिङ्गशब्दस्य षष्ठीविभक्तौ एकवचने रूपम्। तथा पञ्चमी विभक्तौ एकवचने अपि एवमेव भवति। लिखतः इति लिखत् इति शत्रुप्रत्ययान्तस्य पुल्लिङ्गे पञ्चमी विभक्तौ तथा षष्ठी विभक्तौ च एकवचने रूपम्। छात्रायाः इति विशेष्यम् अस्ति। छात्रा इति
आकारान्तस्त्रीलिङ्गस्य पञ्चमीविभक्तौ एकवचने तथा षष्ठीविभक्तौ एकवचने च रूपम्। छात्रायाः इति लिखन्त्याः इति च द्वयोः शब्दयोः लिङ्गवचनविभक्तयः समानाः सन्ति इति कारणेन रिक्तस्थाने लिखन्त्याः इत्येव भवति। लिखन्त्याः छात्रायाः हस्तात् कलमम् अपतत्। सिंहात् अहं भीतः। गर्जतः सिंहात् अहं भीतः। अत्र गर्जतः गर्जन्त्याः इति पदद्वयं वर्तते। गर्जतः इति गर्जत् इति शत्रुप्रत्ययान्तस्य पदस्य पञ्चमीविभक्तेः एकवचने तथा षष्ठीविभक्तेः एकवचने च रूपम्। गर्जन्त्याः इति गर्जन्ती शब्दस्य स्त्रीलिङ्गे पञ्चमी एकवचने तथा षष्ठीविभक्ति एकवचने च रूपम्। सिंहात् इति सिंहशब्दस्य पुल्लिङ्गे पञ्चमीविभक्तौ एकवचने रूपम्। अतः अत्र रिक्तस्थाने गर्जतः इति पदमेव भवति। गर्जतः सिंहात् अहं भीतः। अध्यापिकानां वासः छात्रावासे एव। अधुना भवन्तः वदन्तु, अत्र कोष्टके किं वर्तते? पाठयन्तीनां पाठयताम् इति पदद्वयं वर्तते। पाठयन्तीनाम् इति शब्दस्य लिङ्गवचनविभक्तयः के? स्त्रीलिङ्गः, षष्ठीविभक्तिः, बहुवचनम्। पाठयताम् इति शब्दस्य लिङ्गवचनविभक्तयः के? पुल्लिङ्गः, षष्ठीविभक्तिः, बहुवचनम्। अत्र रिक्तस्थानानन्तरं विद्यमानं पदं किं वर्तते? अध्यापिकानाम् इति। अस्य लिङ्गवचनविभक्तयः के? स्त्रीलिङ्गः, षष्ठीविभक्तिः, बहुवचनम्। अधुना अत्र रिक्तस्थानादुत्तरं विद्यमानं पदं वर्तते स्त्रीलिङ्गे षष्ठीविभक्तौ बहुवचने। अतः रिक्तस्थाने किं वा पदं भवेत्? पाठयन्तीनाम्। अधुना कथं भवति वाक्यम्? पाठयन्तीनाम् अध्यापिकानां वासः छात्रावासे एव। अधुना अत्र कतिचन वाक्यानि सन्ति। तेषु कतिचन पदानि रेखाङ्कितानि तथा स्थूलाक्षरेषु च लिखितानि सन्ति। तानि पदानि एकवचने सन्ति। तेषां बहुवचनरूपाणि अधुना लिखामः। उदाहरणार्थं, दुग्धं पिबन् शिशुः हसति। अस्मिन् वाक्ये रेखाङ्कितानि पदानि कानि? पिबन्, शिशुः, हसति इति त्रीणि पदानि रेखाङ्कितानि, स्थूलाक्षरेषु च लिखितानि सन्ति। प्रथमं विद्यमानं पदं किम्? पिबन् इति। पिबत् इति शत्रन्तं पदं पुल्लिङ्गे प्रथमाविभक्तौ एकवचने पिबन् इति भवति। तस्य प्रथमाविभक्तौ बहुवचनं कथं भवति? शत्रन्तानां पुल्लिङ्गरूपाणि गच्छत् शब्दवत् भवन्ति। तस्य प्रथमाविभक्ति बहुवचने गच्छन्तः इति भवति। अतः अस्य पिबन् इति शब्दस्य पुल्लिङ्गे प्रथमाविभक्तौ बहुवचने पिबन्तः इति भवति। द्वितीयं पदं वर्तते शिशुः इति। एतत् पदमपि पुल्लिङ्गे प्रथमाविभक्तौ एकवचने वर्तते। शिशु इति उकारान्तः शब्दः। अतः
अस्य रूपाणि गुरुशब्दवत् भवन्ति। गुरुशब्दस्य प्रथमाविभक्तौ बहुवचने किं रूपं भवति? गुरवः इति खलु? अतः शिशुशब्दस्यापि प्रथमाविभक्तौ बहुवचने शिशवः इति भवति। तृतीयं पदं वर्तते हसति इति। हसति इति पदं लट्लकारे प्रथमपुरुष एकवचने वर्तते। अस्य रूपाणि भूधातोः रूपाणि इव भवन्ति। भूधातोः लट्लकारे प्रथमपुरुष एकवचने कथं भवति रूपम्? भवन्ति इति खलु? तथैव अत्रापि हसन्ति इति भवति। अधुना त्रयाणामपि पदानां बहुवचनरूपाणि पश्यामः। पिबन् इत्यस्य पिबन्तः इति, शिशुः इत्यस्य शिशवः इति, हसति इत्यस्य हसन्ति इति भवति। वाक्ये लिखामः दुग्धं पिबन्तः शिशवः हसन्ति। फलं खादन् कपिः उत्कूर्दते। अत्र सर्वाण्यपि पदानि रेखाङ्कितानि स्थूलाक्षरेषु निर्दिष्टानि सन्ति। फलम् इति प्रथमं पदं नपुंसकलिङ्गे प्रथमाविभक्तौ एकवचने वर्तते। अस्य बहुवचनं नाम प्रथमाविभक्ति बहुवचनं खलु? अस्य रूपाणि गृहशब्दवत् भवन्ति। गृहशब्दस्य प्रथमाविभक्ति बहुवचने रूपं कथं भवति? गृहाणि इति खलु? तर्हि फलशब्दस्य प्रथमाविभक्तौ बहुवचने कथं भवति रूपम्? फलानि इति। खादन् इति शत्रुप्रत्ययान्तस्य प्रथमाविभक्तौ एकवचने रूपम्। अस्य प्रथमाविभक्तौ बहुवचने किं रूपं भवति? खादन्तः इति। कपिः इति तृतीयं पदं वर्तते। कपि इति शब्दः इकारान्तः पुल्लिङ्गः प्रथमाविभक्तौ एकवचने वर्तते। अस्य रूपाणि हरिशब्दवत् भवन्ति। हरिशब्दस्य प्रथमाविभक्तौ बहुवचने किं रूपं भवति? हरयः इति। तर्हि कपिशब्दस्यापि प्रथमा बहुवचनरूपं किं भवति? कपयः इति। उत्कूर्दते इति चतुर्थः शब्दः। उत्कूर्दते इति पदं लट्लकारे प्रथमपुरुष एकवचने वर्तते। अस्य रूपाणि सेवते इव भवन्ति। तर्हि लट्लकारे बहुवचने कथं भवति रूपम्? सेवन्ते इति खलु? उत्कूर्दते इत्यस्य उत्कूर्दन्ते इति भवति। अधुना चतुर्णामपि पदानां बहुवचनानि पश्यामः। फलं फलानि, खादन् खादन्तः, कपिः कपयः, उत्कूर्दते उत्कूर्दन्ते इति। वाक्यमेवं भवति। फलानि खादन्तः कपयः उत्कूर्दन्ते इति। मेघगर्जनं श्रुत्वा मयूरः नृत्यति। अत्र मयूरः नृत्यति इति शब्दद्वयस्य च स्थूलाक्षरेण निर्देशः तथा रेखाङ्कनं च कृतं वर्तते। मयूर इति शब्दः अकारान्तः पुल्लिङ्गः च। अस्य रूपाणि रामशब्दरूपाणि इव भवन्ति। अतः मयूरशब्दस्य प्रथमा बहुवचनरूपं भवति मयूराः इति। अनन्तरं वर्तते नृत्यति इति। नृत्यति इति शब्दः लट्लकारे प्रथमपुरुषे एकवचने वर्तते। अस्य बहुवचनम् अधुना लेखनीयं भवति। नृत्यन्ति इति।
अधुना पदद्वयस्यापि बहुवचनं पश्यामः। मयूरः मयूराः, नृत्यति नृत्यन्ति इति। वाक्यमेवं भवति। मेघगर्जनं श्रुत्वा मयूराः नृत्यन्ति। पाठं स्मरन्ती कन्या अस्वपीत्। अत्र स्मरन्ती कन्या अस्वपीत् इति त्रीणि पदानि रेखाङ्कितानि स्थूलाक्षरेषु च निर्दिष्टानि सन्ति। स्मरन्ती इति पदं शत्रन्तं स्त्रीलिङ्गे वर्तते। प्रथमा विभक्तौ एकवचने वर्तते। अस्य बहुवचने विपरिणामः कथं करणीयः? पश्यन्तु, स्त्रीलिङ्गे शत्रन्तस्य रूपाणि कथं भवन्ति इति उक्तम्? नदीशब्दवद् भवन्ति इति खलु? तर्हि नदीशब्दस्य प्रथमा बहुवचनं रूपं कथं भवति इति वदन्तु। नद्यः इति। तर्हि स्मरन्ति इत्यस्य किं भवति? स्मरन्त्यः इति खलु भवति? द्वितीयं वर्तते कन्या इति। अस्य लिङ्गः स्त्रीलिङ्गः, विभक्तिः प्रथमा विभक्तिः, वचनम् एकवचनम्। अस्य शब्दस्य रूपाणि रमाशब्दस्य रूपाणि यथा भवन्ति तथैव भवन्ति। रमाशब्दस्य प्रथमा बहुवचनरूपं कथं भवति? रमाः इति खलु? कन्याशब्दस्य प्रथमा बहुवचनं भवति कन्याः इति। अस्वपीत् इति स्वप् धातोः लङ्लकारे प्रथमपुरुषे एकवचने रूपम्। अस्य बहुवचनं भवति अस्वपन् इति। त्रयाणां बहुवचनरूपाणि एवं भवन्ति। स्मरन्ती, स्मरन्त्यः, कन्या, कन्याः, अस्वपीत्, अस्वपन्। वाक्यं भवति पाठं स्मरन्त्यः कन्याः अस्वपन्। अध्यापयन् शिक्षकः श्यामपट्टे लिखति। अस्मिन् वाक्ये अध्यापयन् शिक्षकः लिखति इति त्रीणि पदानि स्थूलाक्षरेषु सन्ति, तथैव रेखाङ्कितानि च सन्ति। अध्यापयन् इति शब्दः शत्रन्तः पुल्लिङ्गे प्रथमाविभक्तौ एकवचने वर्तते। अस्य बहुवचनं भवति अध्यापयन्तः इति। शिक्षकः इति पुल्लिङ्गे प्रथमाविभक्तौ एकवचने वर्तते। अस्य बहुवचनं भवति शिक्षकाः इति। लिखति इति लट्लकारे प्रथमपुरुष एकवचने वर्तते। अस्य बहुवचनं भवति लिखन्ति इति। त्रयाणां बहुवचनम् एवं भवति। अध्यापयन्, अध्यापयन्तः, शिक्षकः, शिक्षकाः, लिखति, लिखन्ति। वाक्यमेवं भवति अध्यापयन्तः शिक्षकाः श्यामपट्टे लिखन्ति। पाषाणं त्रोटयन् कर्मकरः स्वेदं परिमार्जयति। अस्मिन् वाक्ये त्रोटयन्, कर्मकरः, परिमार्जयति इति त्रीणि पदानि रेखाङ्कितानि तथा स्थूलाक्षरेषु च निर्दिष्टानि सन्ति। त्रोटयन् इति पदं शत्रन्तः पुल्लिङ्गे प्रथमाविभक्तौ एकवचने वर्तते। अस्य बहुवचनं भवति त्रोटयन्तः। कर्मकरः अकारान्तः पुल्लिङ्गे प्रथमाविभक्तौ एकवचने वर्तते। अस्य बहुवचनं भवति कर्मकराः इति। परिमार्जयति लट्लकारे प्रथमपुरुषे एकवचने वर्तते। अस्य बहुवचनं भवति परिमार्जयन्ति इति। वाक्यमेवं भवति पाषाणं त्रोटयन्तः कर्मकराः स्वेदं परिमार्जयन्ति। पिता रामदासः
पुत्रस्य दिनचर्यां दृष्ट्वा चिन्तितः। दिनचर्यां परिवर्तयितुं पित्रा चिन्तितम्। पिता पुत्रं रात्रौ शयनपूर्वं तं बोधयति। किं कुर्वन् जीवनं यापनीयम् इति। अत्र एकत्र किं कुर्वन् इति वर्तते, अन्यत्र जीवनं यापयेत् इति च वर्तते। उभयोः मेलनेन वयमपि ज्ञास्यामः यत् पिता पुत्रं प्रति किमुक्तवान् इति। हसन्, पठन्, धावन्, स्नातुमिच्छन्, क्रीडन्, सभायां तिष्ठन्, उपविशन् इति एकस्मिन् स्तम्भे वर्तते। अन्यस्मिन् स्तम्भे वाहनम् आरोहेत्, जलं न पिबेत्, जलोग्रवेगं न अवगाहेत्, उत्थाय अतिथिजनान् अभिवादयेत्, भोजनं न खादेत्, मनः न अनुभ्रामयेत्, नखान् न वादयेत् इति। उदाहरणार्थं, सभायां तिष्ठन् नखान् न वादयेत्। सभायां तिष्ठन् इति का स्तम्भे वर्तते। सभायां तिष्ठन् वाहनं न आरोहेत् इति भवति वा? जलं न पिबेत् इति भवति वा? जलोग्रवेगं न अवगाहेत् इति भवति वा? नैव खलु। नखान् न वादयेत् इति भवति। सभायां तिष्ठन् नखान् न वादयेत् इति भवति। एवमेव अन्यानि अपि भवन्ति। हसन् इत्यनेन सह उत्थाय अतिथिजनान् अभिवादयेत् इति युज्यते। हसन् उत्थाय अतिथिजनान् अभिवादयेत् इति भवति। पठन् मनः न अनुभ्रामयेत्। धावन् भोजनं न खादेत्। स्नातुमिच्छन् जलोग्रवेगं न अवगाहेत्। क्रीडन् जलं न पिबेत्। उपविशन् वाहनं न आरोहेत्। अस्माभिः अधीतांशाः। शत्रुप्रत्ययः धातुभ्यः भवति, यथा पठ, शत्रु, पठत्। शत्रुप्रत्यये शकारस्य ऋकारस्य च लोपः भवति। अत् इति अवशिष्टः भवति। शत्रुप्रत्ययः वर्तमानकाले भवति। शत्रुप्रत्ययः परस्मैपदी धातोः एव भवति, यथा पठति, पठत्। प्रत्ययः कर्तुः विशेषणं भवति। शृण्वन् बालकः लिखति। शत्रुप्रत्ययान्ताः त्रिषु लिङ्गेषु भवन्ति, यथा पुल्लिङ्गे पिबन्, स्त्रीलिङ्गे पिबन्ति, नपुंसकलिङ्गे पिबत्। मित्राणि, एतावता वयं नवदशाभ्यासस्य द्वितीयं भागं पठितवन्तः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।